अथैकोनत्रिंशः सर्गः। खरन्तु विरथम् रामो गदापाणिमवस्थितम् मृदुपूर्वम् महातेजाः परुषम् वाक्यमब्रवीत्। गजाश्वरथसम्बाधे बले महति तिष्ठता कृतम् ते दारुणम् कर्म सर्वलोकजुगुप्सितम्। उद्वेजनीयो भूतानाम् नृशंसः पापकर्मकृत् त्रयाणामपि लोकानामीश्वरोऽपि न तिष्ठति। कर्मलोकविरुद्धम् तु कुर्वाणम् क्षणदाचर तीक्ष्णम् सर्वजनो हन्ति सर्पम् दुष्टमिवागतम्। लोभात् पापानि कुर्वाणः कामाद्वायो न बुध्यते हृष्टः पश्यति तस्यान्तम् ब्राह्मणीकरकादिव। वसतो दण्डकारण्ये तापसान् धर्मचारिणः किन्नु हत्वा महाभागान् फलम् प्राप्स्यसि राक्षस। न चिरम् पापकर्माणः क्रूरा लोकजुगुप्सिताः ऐश्वर्यम् प्राप्य तिष्ठन्ति शीर्णमूला इव द्रुमाः। अवश्यम् लभते कर्ता फलम् पापस्य कर्मणः घोरम् पर्यागते काले द्रुमः पुष्यमिवार्तवम्। न चिरात् प्राप्यते लोके पापानाम् कर्मणाम् फलम् सविषाणामिवान्नानाम् भुक्तानाम् क्षणदाचर। पापमाचरताम् घोरम् लोकस्याप्रियमिच्छताम् अहमासादितो राज्ञा प्राणान् हन्तुम् निशाचर। अद्य भित्त्वा मया मुक्ताः शराः काञ्चन भूषणाः विदार्यातिपतिष्यन्ति वल्मीकमिव पन्नगाः। ये त्वया दण्डकारण्ये भक्षिता धर्मचारिणः तानद्य निहतः सङ्ख्ये ससैन्योऽनुगमिष्यसि। अद्य त्वाम् निहतम् बाणैः पश्यन्तु परमर्षयः निरयस्थम् विमानस्था ये त्वया निहताः पुरा। प्रहरस्व यथा कामम् कुरु यत्नम् कुलाधमा अद्य ते पातयिष्यामि शिरस्तालफलम् यथा। एवमुक्तस्तु रामेण क्रुद्धः सम्रक्तलोचनः प्रत्युवाच ततो रामम् प्रहसन् क्रोधमूर्च्छितः। प्राकृतान् राक्षसान् हत्वा युद्धे दशरथात्मजा आत्मना कथमात्मानमप्रशस्यम् प्रशंससि। विक्रान्ता बलवन्तो वा ये भवन्ति नरर्षभाः कथयन्ति न ते किञ्चित् तेजसा चातिगर्विताः। प्राकृतास्त्वकृतात्मानो लोके क्षत्रियपांसनाः निरर्थकम् विकथन्ते यथा रामविकथसे। कुलम् व्यपदिशन् वीरः समरेकोऽभिधास्यति मृत्युकाले तु सम्प्राप्ते स्वयमप्रस्तवेस्तवम्। सर्वथा तु लघुत्वम् ते कथते न विदर्शितम् सुवर्णप्रतिरूपेण तप्तेनेव कुशाग्निना। न तु मामिह तिष्ठन्तम् पश्यसि त्वम् गदाधरम् धराधरमिवाकम्प्यम् पर्वतम् धातुभिश्चितम्। पर्याप्तोऽहम् गदापाणिर्हन्तम् प्राणान् रणे तव। त्रयाणामपि लोकानाम् पाशहस्त इवान्तकः कामम् बह्वपि वक्तव्यम् त्वयि वक्ष्यामि न त्वहम्। अस्तम् प्राप्नोति सविता युद्धविघ्नस्ततो भवेत् 14,000 राक्षसानाम् हतानि ते। त्वद्विनाशात् करोम्यद्य तेषामश्रुप्रमार्जनम् इत्युक्त्वा परमक्रुद्धः स गदाम् परमाम् गदाम् खरश्चिक्षेप रामाय प्रदीप्तामशनिम् यथा। खरबाहुप्रमुक्ता सा प्रदीप्ता महती गदा भस्मवृक्षांश्च गुल्मांश्च कृत्वा गात्तत्समीपतः। तामापतन्तीम् महतीम् मृत्युपाशोपमाम् गदा अन्तरिक्षगताम् रामश्चिच्छेद बहुधा शरैः। सा विशीर्णाशरैर्भिन्ना पपातधरणीतले गदा मन्त्रौषधिबलैर्व्यालीव विनिपातिता। इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये अरण्यकाण्डे 29 सर्गः।